मरकतरुचां प्रचादेशं महेश्वरचक्षुषाम् अमृतलहरीपूरं पारं भवाक्षपयोनिधेः शुचिरितफलं काञ्चीबाजोजनस्य पचेलिमं हिमशिखरिणो वंशस्तैक्यं मतं समुपास्महे प्रणमनदीनारम्भे कम्पानदीसखी तावके सरसकवितोन्मेषः पूषा सतां समुदं चिन्तः प्रतिभटमहाप्रौढप्रोद्युत्कवित्वकुमुद्वतीं नयति तरसा निद्रामुद्रां नगेश्वरकन्यके शमितजडिमारम्भा कम्पातटीनिकटेचरी निहतदुरितस्तोमा सोमातमुद्रितकुन्तला फलितसुमनो वाञ्छा वाञ्छायुधी परदेवता सफलयतु मे नेत्रे गोत्रेश्वरप्रियनन्दिनी मम तु पीड्या ज्याड्जातिरेका कथं त्वया कुमुदसुषुमा मैत्रीपात्रीवतं सितकुन्तलां जगति शमितस्तम्भां कम्पानदीनिलयामसौ श्रीयतिः गलत्तन्द्राचन्द्रावतं स सधर्मिणीं परिमलपरिपाकोद्रेकं पयोमुचि काञ्चने शिखरिणि पुनर्धर्मधीभावं शशिन्यरुणातपम् अपि च जनयन् कम्बोर्लक्ष्मीरनम्बुनीकोऽप्यसौ कुसुमधनुषः काञ्चीदेशे च कास्ति परक्रमः पुरदमयितुर्वामोत्सङ्गस्थलेन रसज्ञया सरसकविताभाजा काञ्चीपुरोदरसीमया तटपरिसरेर्निहाराद्रेर्वचोभिर कृत्रिमैः किमिव न तुलामच्छेतो महेश्वरी काहते नयनयुगली अस्माकीनां कदानुफले ग्रहीम् विदधति गतो व्याकुर्वाणा गजेन्द्रचमत्क्रियां मरकतरुचो महेशनघनस्तनमित्राः सुकृतविभावाः प्राञ्चः काञ्चीवतं स तुरन्धराः मनसि जेसः पारम्पर्यं मरन्दच्छूरीसुवां कविकुलगिरां कन्दं कम्पानदीतटमण्डनं मधुरललितं मत्कं चक्षुरमनीशमनोहरं पुरविजयनः सर्वस्वं तत्पुरसकुरुते कदा शिथिलिततमोलीलां नीलारविन्दविलोचनां दहनविलसत्फालां श्रीकामकोटिमुपास्महे करद्रुतसच्छूलां कालारिचित्तहरां परां मनसि जकृपालीलां लोलालकामालिकेक्षणां कला लीलाशलाकविकुलवचः कैरभवनी शरज्जोत्स्नाधारा शशिधरा शिशुश्लाघ्यमुकिटी पुनीतेनः कम्पापुलिनतटसौहार्दतरला कदा चक्षुर्मार्गं कनकगिरिधनुष्कामहिषी